सिक्सव रूपाज ग्रहण खत्र मालिनी सकलाज कलंक रहिताज सकल लोकैक करते सकल लोकैक भत्रे सकल लोकैक समर्थ्रे सकल लोकैक लो गुरुवे सकल लोकैक साक्षीने सकल निगम गुह्याज सकल वेदांत पारगाज सकल लोक वर प्रदाज सकल लोक शंकराज शशाक शेखराज शाश्वत निजावासाज निराभासाज निरामजाज निर्मलाज निर्लोभाज निर्मदाज निश्चिताज निरहंकाराज निरंकुशाज निष्कलंकाज निर्गुणाज निष्कामाय निरुपद्रवाय निरवद्याय निरन्तराय निष्कारणाय निरन्तकाय निष्प्रपञ्चाय निस्सङ्गाय निर्द्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पाय निर्भजाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्थूलाय निस्संशयाय निरंजनाय निरुपम विभवाय नित्यशुद्ध बुद्ध परिपूर्ण सच्चिदानंदाद्वयाय परम शांत स्वरूपाय तेजो रूपाय तेजो मयाय जय जय भद्रावतार महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खड्वाङ्ग खड्ग चर्म पाषाङ्गुष डमरु शूल चाप बाण गदा शक्ति भिन्धिपाल तोमर मुसल मुद्गर पाश परिघ भुषुण्डि क्षतघ्नी चक्राध्यायुध भीषणकर सहस्रमुख दंष्ट्राकरालवदन विकटाट्टहास विस्फारितब्रह्माण्डमण्डल नागेन्द्रकुण्डल नागेन्द्रहार नागेन्द्रवलय नागेन्द्रचर्मधर मृत्यञ्जय त्रम्बक त्रिपुरान्तक विश्वरूप निपाक्ष विश्वर वृषभवाहन विषभूषण विश्व मुख सर्वोरक्षरक्ष ज्वल्ज्वल महामृत्युम अवमृत्युभ नाशय नाशय चोरभज उत्सादय उत्सादयज शमय शमयज मारज मारज मम शत्रूल उच्चाटय उच्चाटय त्रिशूलेन विधारय विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्धि छिन्धि खड्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषज बाणैः सन्ताडय सन्ताडय रक्षांसि भीषज भीषज भूतानि विद्रावय विद्रावय कूष्माड मारीच वेताल ब्रह्म राक्षसगना सन्सज सन््राससज मभय गुर गुरो विस्तम्मा आश्वासज आश्वासज नरक उधर उधर सज्जीवजीभज क्षुत्रभ्यांमा आप्याजज आप्याज दुखा मनंदय आनंदज

देवदेवोत्तमदेवताः सार्वभौम अखिलाण्डकोटिब्रह्माण्डनायक श्रीनित्यानन्दीश्वरी पराशक्तिसमेत श्रीनित्यानन्दीश्वरपरमशिव परमशिव द्राविडवेदमवधारय तिरुच्छित्रम् बलम् துளமதியுடை மறி தோன்று கையினர் யாரிடம் உளமதியுடையவர் வைகலோங்கிய வளமதி தடவிய மாட கோயிலே மெய கம்மிளிரும் வேதியர் மைய கண்மலை மகளொடும் வைகிடம் வையகம் மகிழ்ந்தர வைகள் மேற்றிசை செய்ய கண்வளவன் முன் செய்த கோயிலே சிவா திருச்சிற்றம்பலம் देवदेवोत्तमं देवताः सार्वभौमम् अखिलाण्डकोटिब्रह्माण्डनायकम् श्रीनित्यानन्देश्वरीपराशक्तिसमेतम् श्रीनित्यानन्देश्वरपरमशिवम् अष्टपुष्पैरभ्यर्च्य ओम दर्वस्य आप्ति सर्वस्य जित्ति सर्वमेवतेना आप्नोति सर्वं जजति तन्नहेषाय भृमहे वाक्शुद्धाय धीमहि तन्नश्वव प्रजोदयात उरीमिमाज सलेदानि दक्षत्य एकवधी उपधी उपदेसा दुष्पदिष्टावधी नवपदी वभूपुरे तहस्त्रा अक्षरा परमेवयो मन्नं हंसाय भृमहे परममहंसाय धीमहि अन्नो हंसप्रचोदयात् श्रीनित्यानन्देश्वरीपराशक्तिसमेत श्रीनित्यानन्देश्वरपरमशिवायमः सर्वोपचारपूजार्थे सर्वापराधक्षमाप्रार्थे समस्तमङ्गलप्राप्त्यर्थे महामङ्गलकर्पूरनीराधनं सन्दर्शयामि रक्षान्धारयामि स्वस्तिप्रजाभ्यः परिपालय न्यायेन मार्गेण महिम् महेशाः गोब्राह्मणेभ्यः शुभमस्व नित्यम् लोका समस्ता सुखिनो भवन्तु काले वर्षतुपर्जन्यः पृथिवी सस्यशालिनी देशो परहितः ब्राह्मणा सन्तु निर्भजाः इति स्वस्तिमन्त्रार्था सत्यासबला भवन्तु इति भवन्तो महान्तोऽनुगृह्णन्तु दुर्जनः सज्जनोऽभुजात् सज्जनः शान्तिमाप्नुजात् शान्तोमुच्चेदबन्धेभ्यः मुक्षस्थान्यान्विमोदयेत् इति भवन्तो महान्तो नु तथास्तु अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनास्सधनाः सन्धु दीवन्धरदर्शतम् इति भवन्तो महान्तोऽनुगृह्णन्तो तथास्तु राजा धर्मपतिः प्रजासुजरिताः पूजाधना सज्जनाः सत्कर्मप्रवराद्विजाः प्रतिदिनम् विद्या अनभद्या सदा वाणी सन्निहिता शिरङ्गविभुकैः सानन्दमव्याकुलाः सर्वे सन्तु वैदिकधर्म अनुष्ठातारः सौजन्यसन्तोषिणः इति स्वस्तिमन्त्रार्था सत्यासफला भवन्तु इति भवन्तो महान्तो महान्तोऽनुगृह्णन्तु तथास्तु येषाम् देवदेवानाम् महादेवानाम् अखिलाण्डकोटिब्रह्माण्डनायकानाम् सकलभुविसृष्टिस्थितिसंहारतिरोभाव अनुग्रहाख्यपञ्चकृत्यपरायनानाम् आदिमध्यान्तरहितानाम् అప్రమేహపరాక్రమాం తగోచరాం శ్రీ నిత్యానందేశ్వరి శ్రీనిత్యానందేశ్వర సమేత శ్రీ నిత్యానందేశ్వర శ్రీ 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 కైలాసోన్నత ఆదిగరు అరుణగిరియోగీశ్వరస్వరూపా శ్రీకాళభైరవమహాకాళీస్వూపా శ్రీకైలాసోన్నతశాంతశ శ్యామలాపీఠారుూఢానాక్షీసున్నస్వూపానా श्रीपार्वती परशिवपुत्ररत्नकुमारगुरुमह्यतुल्यावताराणाम् श्रीपार्वतीस्सन्यपानद्धदिव्यज्ञानविश्रुतसकलनिगमागमसारभूतत्राविडवेदप्रवर्तकानाम् श्रीमत्पर परमशिवकरुणासमधिगतमुक्कामजतुरश्रयाणस्थापकानां शैवसमयकर्तॄणाम् सर्वज्ञपीठारूढानाम् श्रीजगद्गुरो श्रीज्ञानसम्बन्धदेशिकस्वामिनाम् अवतारभूतानाम् तत्पुनरुद्रुतसर्वज्ञपीठारूढानाम् सज्ञानसाम्राज्यशासकानाम् त्रिणवत्युत्तरद्विशततमगुरुमहासन्निधानानाम् महानिर्वाणिपीठस्य अष्टोत्तरसहस्रश्रीमहामण्डलीश्वराणाम् श्रीमत्परमहंसानाम् परिव्राधकाचार्यवर्याणाम् सच्चिदानन्दप्रणवस्वरूपानाम् श्रोत्रियब्रह्मनिष्ठानाम् नित्योत्सवनित्यमङ्गलनित्यकल्याणनित्यरजितनित्यानन्दपीठमहासंस्थानमहासंहासनपीठकर्तॄणाम् जगद्गुरूणाम् भगवान्शीलश्रीपरमहंसनित्यानन्दश्रीज्ञानसम्बन्धदेशिकपरमाचार्यस्वामिनाम् पादारविन्दयोः भक्तिसिद्धिः समेधाम् सहकुटुम्बानाम् सकलैश्वर्यप्राप्तिः गुरुकृपाकटाक्षसिद्धिः क्षेमस्थैर्यवीर्यविजय आजुरारोग्य ऐश्वर्याणाम् अभिवृद्धिः अरोगदृढगाद्रतासिद्धिः आचन्द्रार्कवंशाभिवृद्धिः धर्मार्थकाममोक्षचतुर्विधबलपुरुषार्थसिद्धिः सर्वेषाम् मनसा चिन्तितसर्कार्यानुकूलसिद्धिः सर्वदेवदेवीस्वरूपस्य सद्गुरुनित्यानन्ददेवस्य सादारविन्दजोः अचञ्चलाभक्तसिद्धिः श्रीसद्गुरुप्रसादेन सकुटुम्बस्य ज्ञानवैराग्यजीवन्मुक्तिप्राप्तिश्च भूयात् इति भवन्तो महान्तोऽनुगृह्णन्तु तथास्तु सर्वे जनाः सुखिनः सन्तु तथास्तु सर्वेषां श्रान्तिर्भवतु तथास्तु समस्तसन्मङ्गलानि सन्तु तथास्तु सर्वत्र नित्यानन्दध्वजारोहणम् भवतु तथास्तु सर्वेषाम् भगवान् शीलश्रीपरमहन्तनित्यानन्दश्रीज्ञानसम्बन्धदेशिकपरमाचार्यस्वामिनाम् परिपूर्णकृपाकटाक्षसिद्धिः अस्तु तथास्तु अयम् धर्मः उत्तरोत्तरमभिवृद्धिरस्तु तथास्तु सर्वम् श्रीसद्गुरुपादुकार्पणमस्तु ओम् नित्यानन्दम् मङ्गलम् कल्पवृक्षाय मङ्गलम् ज्ञानदायिने सदाशिवाय श्रीनित्यानन्देश्वराय मङ्गलम् मङ्गलम् श्रीविद्याम्बायै मङ्गलम् कामदाजिन्यै सर्वमङ्गलधात्री नित्यानन्देश्वर्यै मङ्गलम् मङ्गलम् गुरुदेवाय मोक्षमूलाय मङ्गलम् त्यानन्दाय गुरवे मङ्गलम् मूलमन्त्रम् यथा शक्तिधत्वाम् यत्किञ्चित्कर्म देवेश सदा सुकृतदुष्कृतं तन्मे शवधस्तस्य भुञ्ज्वक्षवयशङ्कर शिवोधाता दाता शिवो भोक्ता शिव सर्वम इदं सकत शिवो यजति सर्वत्र यष्टि भस्सोहमेवतो ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शान्तिः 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 शान्ति, हरि ओम दत्त सर्वम सतगुरु पादुका अर्पण